एवमनन्देशबलान्निदो पूर्वादिशो अधर्माय नमः, अन्याणाय नमः, अवैराग्याय नमः, नैसर्याय नमः, दक्षिणोत्तरमध्येषु राजसाय नमः, तामसाय नमः, सात्विकाय नमः। तन्मध्ये ॐ श्रीं सिंहासनान्मसम्भोज्य ददाह योगासनं भूतरूपेण कोणेषु पादाकृतयुगादयाः रक्तशुक्लप्रभं मिश्रं श्यामञ्जयुगवर्णकं कृतयुगाय नमः, त्रेतायुगाय नमः, द्वापरयुगाय नमः, कलियुगाय नमः। अव्यक्तो नियतिः कलाच्यते चतुष्टयम् अव्यक्तस्फटिकापासो नियति साञ्जनिधिः कालोडाटमि पुष्पामः कलाभिन्नाञ्जनप्रभा मृगादिस्फालिका प्रोक्ता मध्यपादश्च केशवः। पूर्वादि अव्यक्ताय नमः, नियतये नमः, कालाय नमः, कलाय नमः। तन्मध्ये ॐ ह्रीं केशवाय नमः, नैऋत्याम् ॐ ह्रीं अदच्युतनाय नमः, ऐशान्याम् ॐ ह्रीं ऊर्ध्वच्युतनाय नमः। तन्मध्ये ह्रीं योगासनाय नमः सम्भोज्य ददाह पद्मासनं माणिक्यसदृशं गन्धं नालं नीलसमप्रभम् अङ्कुरन्दुप्रभालापं दलं रजतसप्रभं केसरं हेमवर्णाभम् अग्रे मुक्तावलीयुधं। ह्रीं गन्धाय नमः, बीजाय नमः, अङ्गूराय नमः, नालाय नमः, कण्डकेभ्यो नमः, दलेभ्यो नमः, उपदलेभ्यो नमः, केसरेभ्यो नमः। तद्दशामेकराचायां पञ्चाशद्बीजगर्भितां केसराणां सदृष्ट्यां कर्णिकां पूजयेद्ददाह। ह्रीं कर्णिकाय नमः, ह्रीं बीजेभ्यो नमः। तदुपरि ॐ ह्रीं पद्माय नमः, पूर्वादिशान्तकेसरेषु इज्जाय नमः, ज्ञानिये नमः, क्रियाय नमः, वासे नमः, वागीश्वर्ये नमः, ज्वालिन्ये नमः, वामाय नमः, ज्येष्ठाय नमः, कर्णिकामी साणे ॐ ह्रीं रौद्रे नमः। तन्मध्ये ॐ ह्रीं पद्मासनाय नमः सम्भोज्य तदाह विमलासनं दलाग्रवर्ते सूर्यमण्डलाय नमः, ह्रीं सूर्यमण्डलाधिपतये सरस्वत्यै नमः, ह्रीं केसराग्रवर्ते ह्रीं सोममण्डलाय नमः, सोममण्डलाधिपतये महालक्ष्मी नमः, कर्णिकाग्रवर्ते ह्रीं अग्निमण्डलाय नमः, अग्निमण्डलाधिपतये पार्वत्यै नमः, कर्णिकामध्ये ह्रीं शक्तिमण्डलाय नमः, शक्तिमण्डलाधिपतये अघोरशक्त्यै नमः। तन्मध्ये ह्रीं विमलासनाय नमः इति सम्पूज्य।